श्रीमद्भागवतं षष्ठस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच निवृत्तिमार्गकथित आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यद संसृतिः प्रवृत्ते लक्षणश्चैव त्रैगुण्यविषयो मुने यो अशाबलीन प्रकृतेर्गुणसर्ग पुनः पुनः अधर्मलक्षणाना नरकाश्च अनुवर्णिताः मन्वन्तरश्च व्याख्यात आद्य स्वायम्भुवो यतः प्रियव्रत उत्थानबाधो वंशस्तच्चरितानि च दीपवर्ष समुद्रात्रि नत्यदि आनवनस्पतिर्धरामण्डलसंस्थानं भागलक्ष्मणमानतः ज्योतिषां विवराणां च यदेतमस्सुचत् विभुः क्षत्रिचीनो ह्ययं लोके बन्धाक्षेमो अकुतो भयः सुशीला साधवो यत्र नारायणपरायणाः प्रायश्चित्तानि शीर्णानि नारायणपराङ्मुखं न निष्पुनन्ति राजेन्द्र शुराकुम्भमिवाबकाः संस्कृतमन कृष्णपदारविन्दयोगो निवेशितं तद्गुणरागियैदिक न ते यमं पाशभृतश्च तत्पडान् स्वप्ने विपश्यन्ति किचीर्न निष्कृताः अत्र चोदाहरन्तीमम् इतिहासं पुरातनं दूतानामिष्टयमयो संवादस्तं निबोध मे कान्यकुब्जे द्विजः कश्चित् राशीपतिरजामिलग नाम्ना नष्टसदाचारो ताशा संसर्गदूषितः बन्ध्यक्षकैस्तवैश्चोत्यैः गर्गितं वृद्धिमास्थितः बिभ्रत् कुटुम्बम् अशुचिः पादयामास देहिनः एवं निवशस्तस्तस्य लालयानस्य तत्सुतान् कालोऽद्य महान् राजन् नष्टाशीत्यायुषत्समाः तस्य प्रवयसः पुत्रा दशदेशां तु योऽवमग भालो नारायणो नाम्नो पित्रो च दयितो वृषं स भक्तहृदयस्तस्मिन् नर्भगे कलभाषिणी निरीक्षमाणस्तल्लीलां मुमुते जडरो वृषं पुञ्जान प्रपिबन् खादन् बालकस्नेहयन्त्रितः भोजयन् भाययन् मूढो न वेदा कथमन्तकं स एवं वर्तमानोऽज्ञो मृत्युकाल उपस्थिते मदिं चकारदनये भाले नारायणाह्वये स भाषकस्तान् स्त्री दृष्ट्वा पुरुषान् वृषदारुणान् वक्रदुण्डान् ऊर्ध्वरोम्न आत्मानं नेतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयं प्लावितेन स्वरेणोच्चरै राजुहावाकुलेन्द्रियः निशम्य प्रियमानस्य ब्रुवतो हरिकीर्तनं बर्दुर्नाम महाराज भाषता शकशाबतन् सम्भवन्ति हि पत्राणि विपरीतानि चानकाः विकर्षन्तो अन्तर्कृतयात् अजामिलं यमप्रेक्ष्यान् विष्णुदूता वारयामासु रोजसा ऊचो निषेधितास्तांसे वैवस्वतपुरःसराः केयूगं प्रतिक्षेतारो धर्मराजस्य शासनं कश्यपाकुत आयाता कस्मादश्च निषेधत किं देवा उपदेवा वा यूयं किं सिद्धशब्दमाः सर्वे पद्मबला साक्षा वेदकौशेयवाशसक किरीटिनक कुण्डलिनो लसत् पुष्करमालिनक सर्वे च नूत्नवयस सर्वे चारुचतुर्भुजाः धनुर्निशङ्कासी कदाशङ्क चक्राम्बुजश्रियः दिशोऽपि तिमिरालोका कुर्वन्तस्वेन रोचिषा किमर्थं धर्मबालस्य किङ्करादो निषेधत श्रीसुकोवाच इत्युक्ते यमदूतैस्तैर्वासुदेवोक्तकारिणः धान् प्रत्योचुको बृहस्त्येतं मेघनिर्ग्रादया गिरा।